हि अनुग्रहाष्टकम्। ईश्वर उवाच मातज्जगद्रचननाटकसूत्रधाराम् अस्त्वाधूप्रमकलयितुं परमार्दतो यम् ईशोऽप्यमीश्वरपदं समुपैति तादृक् कोऽन्याहस्तवं किमिव तावकमादधातु नामानि किन्तु गृणतस्तव लोकतुण्डे नाढाम्बरं स्पृशति दण्डधरस्य दण्डाः यल्लेशलम्बितभवाम्भु निदिर्यतो यत् त्वन्नामा संस्मृतिरियं न सुनस्तुतिस्ते त्वचिन्तनारदमुल्ल समुल्लसद्राप्रमेया नन्दोद यास्त्य समुदित स्फुटरोमहर्षा मातर्नमामि सुदिनानि सदेत्यमुन्त्वा मभ्यर्थयेऽर्तमिति पुरयतार्दयालो इन्द्रेन्द्रुमौलिविधि केशवमौलिरत्नाम् आरोचिश्च योज्ज्वलितपादसरोजयुग्मे चेतो नतौ मम सदा प्रतिबिम्बिता त्वां भूया भवानि भवनाशिनी भावये त्वां लीलोद्धृततक्षितितलस्य वराहमूर्ते आर्वाराहमूर्तिरखिलार्धकरी त्वमेव प्रालेयर अस्मि सुखलोलसितावतंसां त्वां देवि वामतानुभागाहारहरस्य त्वामाम्भा तप्तकनकौज्ज्वलकान्तिमन्ताम् आर्ये चिन्तयन्ति युवतीतनु मागळान्तां चक्रायुधां त्रिणयनां वरप्रोक्तृवक्त्रां तेषां पदाम्बुजयुगां प्रणमन्ति देवां त्वत्सेवनस्खलितपापचयस्य माता आर्मोक्षोऽपि यस्य न सतो गणनामुपैति देवासुरो रगनृपूजितपादपीठ कस्याश्रियः सकलु भाजनतां न दत्ते किं दुष्करं त्वयि मनोविषयं गतायां किं दुर्लभं त्वयि विधानुवदार्चितायां किं दुर्भरं त्वयि सकृत् स्मृतिमघातयां किं दुर्जयं त्वयि कृतस्तुति वादापुंसाम् इति श्री वाराही अनुग्रह अष्टकम्। ॐ श्री वाराही मात्रे नमः।